ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಆಯುಷ್ಮಾನ್ ಯೋಗ ಮತ್ತು ಸೌಭಾಗ್ಯ ಯೋಗದಲ್ಲಿ ಏಕಾದಶಿ ಬಂದಿದೆ. ಈ ಏಕಾದಶಿಯ ಹೆಸರು ಪಾಪನಾಶಿನಿ ಏಕಾದಶಿ. ಆಮಲಕಿ ಏಕಾದಶಿ ಅನ್ನುವುದು ಈ ಏಕಾದಶಿಯ ಇನ್ನೊಂದು ಹೆಸರು. ಈ ಏಕಾದಶಿಗೆ ಆಮಲಕಿ ಏಕಾದಶಿ ಅನ್ನುವ ಹೆಸರು ಹೇಗೆ ಬಂತು ಅಂತ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಈ ಪಾವನ ದಿನ ನಾವು ಶ್ರೀ ವೆಂಕಟರಮಣ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀರಂಗ ದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ಕೇಳಿದ್ರೆ ಅನೇಕ ಲಕ್ಷ ಜನ್ಮಗಳ ಪಾಪಗಳು ನಾಶವಾಗುತ್ತವೆ, ಚಿಂತೆಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ, ಮನೋಕಾಮನೆಗಳು ಈಡೇರುತ್ತವೆ, ಶನಿ ಸಾಡೆಸಾತಿಯ ದುಷ್ಪ್ರಭಾವ ಕಡಿಮೆಯಾಗುತ್ತದೆ, ನವಗ್ರಹ ದೋಷಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ, ರೋಗ ಶಮನವಾಗುತ್ತದೆ, ದೌರ್ಭಾಗ್ಯ ದೂರವಾಗುತ್ತದೆ, ದೀರ್ಘಾಯುಷ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಇವತ್ತು ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರ ಪೂಜೆಯನ್ನು ಮಾಡಿ ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ ಮತ್ತು ನೈವೇದ್ಯಕ್ಕೆ ಹಣ್ಣು ಹಂಪಲುಗಳ ಜೊತೆ ಆಮಲಕಿ ಅಂದರೆ ನೆಲ್ಲಿಕಾಯನ್ನು ಅರ್ಪಿಸಿ ಮತ್ತು ಸಂಜೆಯ ಸಮಯದಲ್ಲಿ ಈ ನೆಲ್ಲಿಕಾಯನ್ನು ತಿನ್ನಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ತುಂಬ ಬೇಗ ಫಲ ಸಿಗುತ್ತದೆ. ಈ ಏಕಾದಶಿಯಂದು ಆಮಲಕಿ ವೃಕ್ಷವನ್ನು ಅಂದರೆ ನೆಲ್ಲಿಕಾಯಿಯ ಮರವನ್ನು ಪೂಜಿಸಲಾಗುತ್ತದೆ ಮತ್ತು ಆಮಲಕಿಯನ್ನು ದೇವರಿಗೆ ಅರ್ಪಿಸಲಾಗುತ್ತದೆ. ಹಾಗಾಗಿಯೇ ಈ ಏಕಾದಶಿಗೆ ಆಮಲಕಿ ಏಕಾದಶಿ ಅನ್ನುವ ಹೆಸರು ಬಂತು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಫಾಲ್ಗುಣ ಮಾಸ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಕ್ಷ್ಮಿ ಜೋಶಿ. ಲಕ್ಷ್ಮಿ ಜೋಶಿ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಆಮಲಕಿ ವೃಕ್ಷದಲ್ಲಿ ಯಾವ ದೇವರು ವಾಸಿಸುತ್ತಾರೆ? ಎ ಶ್ರೀ ಬ್ರಹ್ಮದೇವರು, ಬಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರು, ಸಿ ಶ್ರೀ ಶಿವದೇವರು, ಡಿ ಶ್ರೀ ಇಂದ್ರದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಪಾಪನಾಶಿನಿ ಏಕಾದಶಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ನಮೋ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ ವಿಭೂಷಾಂ ರಣಕಿಣ ಮಹಿರಾಟ್ ಸೂರಿಕ್ಲುಪ್ತಾಪರಾಧಂ. ತಾಂ ಚಿಂತಾಂ ರಂಗಕ್ಲುಪ್ತಾಂ ವೃಷಗಿರಿಶಿಖರೆ ಸಾರ್ಥಯನ್ ರಂಗನಾಥ ಶ್ರೀವತ್ಸಂ ವಾ. विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्। तां चिन्तां रङ्गक्लुप्तां वृषगिरिशिखरे सार्थयन् रङ्गनाथ श्रीवत्सं वा विभूषां व्रणकिणमहिराट् सूरिक्लुप्तापराधम्।